அண்ணா போட்டுட்டேன் ரெக்கார்டிங். यस्य चैतन्यमात्रेण स्फुरन्ति स्वयमेव हि वाचश्चतुर्विधाः पुंसां भाव्येकं महेश्वरम् वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनिक्रयम् बालानां सुखबोधाय पाणिनियमतेनिः क्रियते पूर्णेन्द्रेण शब्दरूपनिरूपणम् अत्र धातूनां दशलकारेषु केचन लकाराः अत्र सङ्गृहीताः। सङ्गृहीतेषु लकारेषु तत्र प्रथमपुरुष बहुवचन प्रथमपुरुष उत्तमपुरुष मध्यमपुरुष इत्यादि भेदैः एवञ्च तत्रापि एकवचनं द्विवचनं बहुवचनम् इत्यादि भेदैश्च ये ये शब्दाः तत्र भवितुमर्हन्ति ते एव अत्र श्लोकेषु एकीकृत्य अस्माकं सौकर्यार्थम् अस्माकं श्रीचरणैः प्रदत्ताः। तत्र परस्मैपदी लिट् प्रथमपुरुषे एकवचनम् इत्यत्र तावत्पर्यन्तं तस्यैव रूपान्तरं निर्दिश्यते इत्येतत् पर्यन्तम् अस्माभिः पठितमासीत्। सङ्कीर्तयामि सततं तस्मात् सङ्कीर्तयामि सततं ततः परं ययौ निबिडकान् तावत्पर्यन्तम् अस्माभिः पठितमासीत्। ययौ निबिडकाननं युवतिमण्डली मण्डितः तस्यैव रूपान्तरं निर्दिश्यते इत्यनेन लिट् लकारस्य परस्मैपदधातूनां लिट् लकारविशेषाः केचन भवितुमर्हन्ति खलु तस्यैव लिट् लकारस्य प्रथमपुरुष एकवचनस्य रूपान्तरमप्यस्ति तदेव आत औनलः इति सूत्रेण अस्माभिः पठितं सर्वैः स्मर्यते इत्यहं विश्वसिमि। ययौ पपौ जगौ बभौ दध्यौ तस्थौ जज्ञौ ममौ ददौ इत्येतेषु सर्वत्र नलादेशः नलादयः नवपरस्मैपदप्रत्ययाः भवन्ति परस्मैपदानां ते प्रत्ययाः एतेषाम् अपि भवितुमर्हन्ति आकारात् अङ्गात् उत्तरस्य धातोः लिड्लकारस्य नलादयः नवप्रत्ययाः भवितुमर्हन्ति तत्र नल् इत्येव तत्र आदेशः कृतः सर्वत्र एवमेव। तदनन्तरम् आहुर्हि मुनयः सर्वे परं ब्रह्मणिदाकृति कृष्णमेनं विदुःकान्तं गोपनार्यस्तु केवलम् मुनयः ब्रह्मज्ञानिनः सर्वे मुनयः सर्वेपि ब्रह्म अत्र मुनयः नाम मननशीलाः ब्रह्मज्ञानिनः ते तु एवमेव आहुः। एवम् अकथयन् यत् निराकृति परं ब्रह्म नाम निराकृति आकृतिरहितम् अनामरूपं भवति परं ब्रह्म इति ब्रह्मज्ञानिनः एवम् आहुः। आहुः मुनयः सर्वे ये परं ब्रह्म निराकृति आहुर्हि मुनयः सर्वे निराकृति आकृति रहितं तावदेव। ब्रुवन्ति इत्यर्थः आहुः आहुः भ्रूं व्यक्तायां वाचि इति धातुः तत्र लड्लकारे भवति लड्लकारस्य बहुवचनम् इत्यहं मन्ये।
रूपान्तरं ब्रवीति ब्रूतः ब्रुवन्ति इति वदामः खलु तद्वदेव आह आहुः आहुः इति भवति आहुः नाम कथयन्ति आहुर्हि मुनयः सर्वे परं ब्रह्म जागृति परन्तु गोपनार्यः व्रजकिशोर्यः गोपिकाः वृन्दावनस्थाः गोपिकाः येनं कृष्णं केवलं कान्तं विदुः केवलं कान्तं स्वकीयं प्रियतमं स्वकीयं प्रेष्ठम् इत्येव ते अमन्यन्त इत्येव ते विदुः जानन्ति जानन्ति स्म इत्यर्थः इत्येव ते विदुः रासपञ्चाध्याय्याम् अयमेव महान् प्रश्नः परीक्षितः पृष्टः एवं जानन्ति विदुः नाम जानन्ति इति भावः अत्र यद्यपि नाम लट्लकारः प्रयोगः प्रयुक्तः तत्र अस्माभिः यदि कथारीत्या स्वीकर्तव्यं चेत् तर्हि वयं लिड्लकारार्थम् अत्र वयं स्वीकुर्मः जानन्ति विदुः नाम जानन्ति इत्यर्थः अथवा जानन्ति स्म इत्यपि अर्थः भवितुमर्हति नाम चरित्ररीत्या पश्यामश्चेत् परोक्षविषयाः खलु परोक्षविषयमेव खलु इदं चरित्रम् अतः विदुः अस्तु तत्र परीक्षिता पृष्टः प्रश्नः कश्चन एवं भवति कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने पश्यन्तु तदेव पदम् अत्रापि साक्षात् स्थापितं भवति कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमः तासां गुणधियां कथम् इति तत्र प्रश्नः यतोहि जगुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः कृष्णं ब्रह्म इति ते न विदन्ति अपि तु ब्रह्म तु स्वकीयं प्रेष्ठम् इत्येव ते अमन्यन्त ताः अमन्यन्त गोपिकाः एवम् अमन्यन्ते तथा सति कथं तासां साक्षात् नाम ब्रह्म साक्षात्कारः कृतः कथं तासां तु गुणमय रूप देह त्यागः देहद्वय संबंध राहित्यं कथं तासाम् अभूत् देहद्वयं नाम स्थूलं यद् शरीरमस्ति तत् एवञ्च सूक्ष्मं यत् शरीरं लिङ्गशरीरम् इत्युच्यते शास्त्रेषु जहुः गुणमयं देहम् अतः इदमपि शरीरं भौतिकं यत् शरीरं पाञ्चभौतिकं यत् शरीरं भवति तदपि ताभिः त्यक्तं गुणमयं यत् शरीरं लिङ्गशरीरम् इत्युच्यते शास्त्रेषु तदपि ताभिः परित्यक्तं तत् कथं जातं यतोहि कृष्णस्य साक्षात्कारः ब्रह्मत्वेन तासां नाभूत् अपि तु कान्तत्वेनैव खलु अभवत् तथा सति कथं तासां ब्रह्मप्राप्तिः ब्रह्मगतिः कथं लब्धा ताभिः इति तत्र एवं विस्मयाविष्टः अयं परीक्षित् एवम् अपृच्छत् यद्यपि तत्र कृष्णः कान्तः इति ताभिः गोपिकाभिः एवं यदृश्यत तथापि साक्षात् ब्रह्मैव खलु कृष्णः यतोहि अंशांशी भावेन यद्यपि सर्वेऽपि प्राणिनः ब्रह्मांशाः ममैवांशो जीवलोके जीवभूतः सनातनः इति न्यायात् पतिरेव दैवतम् भर्ता हि मम दैवतम् इति सीताम्बायाः अपि वचनमस्ति यद्यपि अयं भर्ता ब्रह्मज्ञानिना तथापि अविद्याविष्टं स्वपतिं यदि काचन पतिव्रता स्त्री दैवतदृष्ट्या यदि परिचरति चेत् तस्याः अपि ब्रह्म साक्षात्कारः भवति इत्युच्यते यतोहि यद्यपि अयं जगत् अंतर्भूतः पतिः तथापि ब्रह्मदृष्ट्या यदि सः
पूजितः स्यात् चेत् तर्हि तेन ब्रह्मज्ञानसिद्धिर्भवत्येव। तत् पातिव्रत्य तपसा तद् भवत्येव। एवं तत् ज्ञानम् अनिवार्यमेव भवति। यदि पति सामान्य भजनात् यदि साक्षात् ब्रह्मज्ञानसिद्धिः भवति चेत् किमु वक्तव्यं? साक्षात् परब्रह्मस्वरूपस्य कृष्णस्य परिचरणात् ब्रह्मज्ञानसिद्धिरिति किमु वक्तव्यं वा? न। यतोहि पतिरेव दैवतम् इति दृष्ट्या यदि ब्रह्मज्ञानं भवति चेत् साक्षात् ब्रह्मस्वरूपभूतं श्रीकृष्णं पतित्वेन यदि वयं चिन्तयामश्चेत् तर्हि तेन साक्षात्कारः न भवित्वा ब्रह्मज्ञानं न सिद्ध्यति वा इति मम ममेयं नाम ममेयं युक्तिर्नास्ति। इयं साक्षात् श्रीधरस्वामिनां उक्तिः। तेषां युक्तिरियं। श्रीधरीय व्याख्याने एव तत्र एवमेव तत्र व्याख्यातं भवति। अतः कृष्णवेन भवेहित्वम् आत्मानम् अखिलात्मनाम् इति अन्यत्रापि कथितं श्रीशुकाचार्यैः। यद्यपि साक्षात् पूर्णं ब्रह्म सनातनम् इति ब्रह्मादयः यं यद् वस्तु निराकृति अर्थात् अनामरूपम् इत्याहुः इति कथयन्ति, गोपनार्यस्तु तमंशं त्यक्त्वा साक्षात् पूर्णं ब्रह्म सनातनम् इति प्रथाम् आपन्नं तदेव वस्तु यद्वस्तु तद्वस्तु एताः गोपिकाः एवं जानन्ति यत् इदं पूर्णं ब्रह्म वस्तु अस्माकं भाग्यवशात् अत्र उपात्तम्, इदं पूर्णं ब्रह्म वस्तु तु अस्माकं कान्तमेव इति। तदेव कृष्णमेनं विदुः कान्तं गोपनार्यस्तु केवलम्। तथा ब्रह्मज्ञानसिद्धिः अनिवार्या एव। ब्रह्मज्ञानसिद्धिर्भूयादेव। अस्तु। विदो लटो वा इति सूत्रेण वेदे इति शब्दः लट् प्रयोगे वेद विदज्ञानि विदो लटो वा इति सूत्रेण नाम तृतीयाध्याये चतुर्थपादे 83तमं सूत्रमिदं भवति। तत्र वेत्ति वेद इति रूपसिद्धिर्भवति। यद्यपि विद् धातवः बहवः सन्ति, चुरादिगणीयः एवञ्च दिवादिगणीयः तुदादिगणीयः इति एवम् अन्येषु गणेषु यद्यपि विद् धातवः बहवः सन्ति, विदलाभे विद विदज्ञाने एवञ्च बहवः धातवः सन्ति। अत्र विदज्ञाने इति योऽयं धातुः स एव गृह्यते। अदादिगणीयः यः धातुः तस्यैव ग्रहणम् अत्र भवति अनेन सूत्रेण। अन्येषां विद्यते इति धातुरस्ति खलु, तत्र अस्य सूत्रस्य प्रवृत्तिर्नेष्यते। वेत्ति वेद वित्तः विदतुः विदन्ति विदुः। नाम अत्र सौकर्यार्थम् अस्माकं श्रीचरणाः अध्यापनकाले एवम् अकथयन् यत् वेत्ति वित्तः विदन्ति, वेत्थ वित्थः वित्थ, वेद विद्व विद्म इति आदौ कथित्वा, नाम रूपद्वये आदौ रूपमेकं स्वीकृत्य तस्य एवं वचनं कार्यम्। एवञ्च अपरं रूपं वेद विदतुः विदुः, वेत्सि विदथुः विद, वेद्मि विद्वः विद्मः इति। एवं वयं वदामश्चेत् तर्हि तत्र अस्माकं कण्ठस्थकरणकाले तत्र इतोपि सौकर्यं भवेत्। अस्तु। अतः विदो लटो वा इति विकल्पेन विदज्ञाने अदादिगणीयस्य विदज्ञाने इति धातोः लट्लकारस्य विकल्पेन रूपान्तरं भवति। अर्थात्
नलादयः नवप्रत्ययाः भवन्ति। तत्र परस्मैपदानां नल् अतुस् उस्थल् इति सूत्रं तत्र नाम समग्रं सूत्रं किम् नाम झटिति विस्मर्यते। परस्मैपदानां नलतुसस् एवं भवति समग्रं सूत्रम् अधुना नाहं स्मरामि। नलादयः नवप्रत्ययाः विहिताः नल् वमाः इति एवं परिसमाप्यते। नलादयः नवप्रत्ययाः भवन्ति। विदज्ञाने इति धातोः अदादिगणीयस्य लट्लकारस्य विषये परस्मैपदस्य प्रत्ययानां विकल्पेन वा इत्युक्तत्वात् अत्र विकल्पः विकल्पार्थः यत्र यत्र वा अन्यत्र स्याम् इति भाषा इति सूत्रेषु भवति तत्र तत्र विकल्पः उच्यते। अत्र विकल्पेण नलादयः नवप्रत्ययाः भवन्ति। नल् अतुस् उस् थल् अणल् वम् इति आदेशाः नलादयः नवादेशाः तत्र भवन्ति। अत एव अत्र विदुः इत्यत्र तत्र नलादेशः कृतः नल् इति आदेशः कृतः अत एव एवं रूपसिद्धिः। अत्र विदुः इत्यत्र नलादयः नलादिषु नवप्रत्ययेषु विदुः इत्यत्र को वा अयं प्रत्ययः प्रयुक्तः इत्युक्तौ उस् इति प्रत्ययः। नल् अतुस् उस् इति भवति खलु उस् इति कश्चन प्रत्ययः अस्ति अत्रैव श्रूयते खलु विदुः विदुः इत्यत्र उस् उस् इति श्रूयते उकारः श्रूयते खलु सकारस्य ससर्जुषोः रुः इत्यनेन एवम् उत्तमं भवति। एवम् उपदेशे अचे अनुनासिक इति इत्यनेन तस्य लोपः खरवसानयोर्विसर्जनीयः इत्यनेन उः विद् उः विदुः इति रूपसिद्धिः एवं तत्र प्रक्रिया भवति। अत एव विदुः इति रूपसिद्धिः। वेद इत्यत्रापि एवमेव वेद इत्यत्र विदो लटो वा इत्यनेन नलादेशः क्रियते। वेद इत्यत्र नलादेशः विदतुः वेद विदतुः इत्यत्र विदतुः तुः इति श्रूयते तर्हि अतुस् इति आदेशः। वेद इत्यत्र नल् इत्यादेशः नल् इत्यत्र वेद इत्यत्र नकारो वा लकारो वा न श्रूयते चेत् आचार्यः इति चेत् नकारस्यापि इत्संज्ञा एवं लकारस्यापि इत्संज्ञा अवशिष्यमाणः वर्णः अकारः अतः वेद इत्येव रूपसिद्धिः। नल् इत्यत्र नकारोऽपि लुप्यते लकारोऽपि लुप्यते। अत्र नकारस्य यः अवशिष्टः वर्णः अकारः वर्तते तस्य एकस्यैव ग्रहणम् अतः वेद वेद इति रूपसिद्धिः। विदतुः इत्यत्र अतुस् विद् प्लस् नलादिषु नवप्रत्ययेषु अतुस् इति प्रत्ययः अतः विदतुः इति रूपसिद्धिः। तत्रापि ससजुषोः रुः एवञ्च उपदेशे अजनुनासिक इत् खरवसानयोर्विसर्जनीयः विदतुः। विदुः इत्यत्र उसादेशः अतुसादेशः उसादेशः எல்லாம் சிரிப்பா இருக்கும் சரி ஆஹூஹி முடைய சர்வே பரபிரம்மணிராகிருதி கிருஷ்ணவேணம் விதுக்காந்தம் கோபநாரிகஸ்து கேவலம் विदुः इत्यत्र रूपसिद्धिः एवं भवति। ब्रुवः पञ्चानाम् आदितः आहो ब्रुवः इति सूत्रेण लट्प्रयोगे आह इति शब्दः। ब्रून् व्यक्तायां धातुः ब्रुवः पञ्चानाम् आदितः आहो ब्रुवः। तृतीयाध्याये चतुर्थपादे नाम चतुरशीतितमं सूत्रमिदं नाम विदो लटो वा इति यत् सूत्रं भवति तदनु विद्यते इदमपि सूत्रम्। अदादिगणीयः अयं धातुः ब्रून् व्यक्तायां धातुः इति धातुः अदादिगणीयः। अत्र ब्रुवः ब्रुवः नाम ब्रून् व्यक्तायां धातुः इत्यत्र ब्रू धातुः इत्यत्र ब्रुवः
अर्थात् ब्रुवः इत्युक्तौ पञ्चमी एकवचनं, पञ्चमी विभक्ति। ब्रू ब्रुवौ ब्रुवः, ब्रुवं ब्रुवौ ब्रुवः इति वयं वदामश्चेत् तत्र पञ्चम्यां ब्रुवः इति रूपसिद्धिः। अर्थात् ब्रू धातोः इति अर्थः लभ्यते। तस्मात् इत्युत्तरस्य इत्यनेन ब्रुवः इत्यत्र पञ्चमी विभक्त्यर्थो ग्राह्यः। ब्रुवः पञ्चानाम् आदितः आहः ब्रुवः इति। अन्ते विद्यमान ब्रुवः इत्यत्र षष्ठी एकवचनम्। आदौ विद्यमानस्य पंचमी एकवचनम्, अन्ते विद्यमानस्य च षष्ठी एकवचनं। ब्रुवः पञ्चानाम् आदितः आहुः ब्रुवः, अन्ते विद्यमानस्य षष्ठी, आदौ विद्यमानस्य च पंचमी। पञ्चानाम् आदितः आहः, तत्र तिप् प्रत्ययः, तिबादयः प्रत्ययाः विहिताः खलु। परस्मैपदस्य तिबादयः प्रत्ययाः कति प्रत्ययाः सन्ति स्मरन्ति वा? परस्मैपदप्रत्ययाः कति प्रत्ययाः भवन्ति? काचन स्मरति वा? न पठितं महोदय। अत्र धातु चेत् 9, नामपदं चेत् 21 इति एव। परस्मैपदप्रत्ययानामेव ग्रहणम्। अत्र कर्तरि लिट् लकारे ब्रू व्यक्तायां वाचे इति अत्र धातूनां मध्ये आह, आहतुः, आहुः, तत्र तदेव भूवः तत्र इति अस्ति खलु। प्रत्ययाः न अस्तु, प्रत्ययाः कति भवन्ति? मम प्रश्नः अयमेव। परस्मैपदप्रत्ययाः कति भवन्ति? सामान्यतया अस्य धातोः इति नियमो न, सामान्यतया तीप्तस्, तीप्तस् झि, सिप्थस् थ, मिब्वस् मस् खलु नवप्रत्ययाः। परस्मैपदे नवप्रत्ययाः, आत्मनेपदे नवप्रत्ययाः। एवं नाम संकलनं कृत्वा तत्र 18 प्रत्ययाः, तदेव तिङ् प्रत्ययाः इति उच्यन्ते खलु। तत्र पञ्चानां परस्मैपदप्रत्ययेषु तत्र पञ्चानां नाम तत्र नवप्रत्ययेषु पञ्चप्रत्ययानामेव, पञ्चानां प्रत्ययानामेव तत्र पञ्चप्रत्ययानां विकल्पेन, तत्रापि विकल्पेन नलादयः नवप्रत्ययाः भवन्ति। अत्रापि एवमेव नलादयः, नलादीनाम् आदेशः क्रियते पञ्चानामेव प्रत्ययानां। तत्र पञ्चानाम् इत्युक्तौ केषाम् इत्याकाङ्क्षा भवेत्। तिप् आदौ विद्यमानः यः तिप् इति प्रत्ययः परस्मैपदे, तस्य विकल्पेन एवञ्च तिप्तस् झि, सिप्थस् इति एतेषां। तिप्तस् झि सिप्थस् अर्थात् प्रथमपुरुषे विद्यमानानां त्रयाणाम् अपि वचनानाम्, एवं मध्यमपुरुषे बहुवचनं विहाय एकवचन द्विवचनयोः, अर्थात् एवमेव ग्राह्यम्। तत्र एतेषां क्रमेण नलादयः पञ्चप्रत्ययाः भवन्ति। पञ्च आदेशाः, क्षम्यतां, प्रत्ययाः न, इमे सर्वेपि आदेशाः। अर्थात् तिप् इत्यस्य नल् इत्यादेशः, तस् इत्यस्य अतुस् इत्यादेशः, एवञ्च झि इत्यस्य उस् इत्यादेशः, उसादेशः, एवं सिप् इत्यस्य थलादेशः। अवशिष्टः किं भवति? तिप्तस् झि सिप्थस् थसः अथुसादेशः। एवं क्रमेण आदेशाः विधीयन्ते अनेन सूत्रेण। ब्रुवः पञ्चानाम् आदितः आहः ब्रुवः इति सूत्रस्य अयमेव अर्थः। अत एव तत्र वयं साक्षात् धातुं पश्यामश्चेत् इदं ज्ञातुं शक्नुमः। आह
ब्रवीति इति भवति। तत्र विकल्परूपत्वात् अस्य आह इति रूपसिद्धिः। आह आहतुः आहुः आत्थ आहतुः तावदेव तावत्पर्यन्तमेव। तदनन्तरं ब्रूथ ब्रवीमि ब्रूवः ब्रूमः तत्र वैकल्पिकरूपं रूपान्तरं न भवति। आदौ पञ्चानाम् इत्युक्तत्वात् पञ्चपरस्मैपदप्रत्ययाणां विकल्पेन नलादयः पञ्च आदेशाः विधीयन्ते अनेन सूत्रेण। ब्रुवः पञ्चानाम् आदितः आहः ब्रुवः अत एव महोदय महोदय इदानीम् अवगतम्। अष्टाध्यायी मध्ये पश्यामः चेत् आह आहतुः आहुः आत्थ आहतुः तत्र पर्यन्तम् अस्ति। मध्यमपुरुषे बहुवचने ब्रूथ इति एव अस्ति। तावदेव तत्र विकल्परूपान्तरं न। आम् तत्र रूपान्तरं न। आदितः पञ्चानां तदेव आदितः पञ्चानाम् इत्युक्तं। सूत्रं पश्यामश्चेत् ब्रुवः पञ्चानाम् आदितः आदितः इत्यनेन तत्र तिक्प्रत्ययः परस्मैपदप्रत्ययेषु नवप्रत्ययेषु आदिमः खलु। आम् महोदय तिक्प्रत्ययः ततः अत्र पञ्चमध्ये एव भवति इति तत्र महोदय गुरुवर्येण उक्तम्। इदानीम् अवगतम्। तदेव अतः एव ब्रुवः पञ्चानाम् आदितः आहो ब्रुवः। ब्रुवः धातोः आदितः पञ्चानां प्रत्ययानाम् आहः ब्रुवः इत्युच्यते। सूत्रस्य अर्थः अयमेव आदितः इत्युक्तत्वात्। अतः क्रमेण भवति, नो चेत् अस्माकं भ्रमो भवेत् नाम कस्य को वा आदेशः। एवं पञ्चानाम् आदितः इत्युक्तत्वात् तत्र नलादीनामपि नवादेशानाम् आदितः पञ्चानामेव ग्रहणम्। अवगच्छन्ति वा? तत्र यथासङ्ख्यम् अनुदेशः समानम् इति न्यायात् सोऽपि न्यायः सर्वत्र प्रवर्तते। अतः तत्रापि एवं नवादेशेषु को वा आदेशो कुत्र ग्राह्यः इत्याकाङ्क्षायाम् आदितः पञ्चानाम् इत्युक्तत्वात् तस्यापि नियमः अत्रापि प्रवर्तते अतः उभयत्र एवम् अस्माकं नाम सुगमावगतिः भवेत् यदि वयम् आह इति लिखामः चेत् पञ्चपर्यन्तम् एव लिखामः। यदि ब्रू इति ब्रू व्यक्तायां वाचि इति लिखामः चेत् तत्र 3 into 3 ब्रवीति ब्रूतः ब्रुवन्ति ब्रवीषि ब्रूतः ब्रूथ ब्रवीमि ब्रूवः ब्रूमः इति लिखामः वा खलु महोदय? एवं परन्तु एवं तत्र एवं विभागं कृत्वा तथा लेखनं नेष्यते शास्त्रेषु। यदा यदा वयं लिखामः तत्र आह ब्रवीति आहतुः एवमेव तत्र रूपद्वयमपि एकत्र संस्थाप्यैव लेखनं निष्यते शास्त्रेषु। विभागं कृत्वा यदि लिखामश्चेत् तर्हि केचन एवं चिन्तयन्ति यत् अयं नाम अयम् अन्यो वा लकारः अयम् अन्यो वा लकारः इति। एकस्यैव लकारस्य लट्लकारस्य रूपान्तरं भवति, रूपद्वयं भवति तावदेव। अतः लेखनसमये एवमेव सर्वत्र पुस्तकेषु वा यदा नाम अस्माभिः यदा अस्माकं श्रीचरणः नाम नः आज्ञापयन् लेखन नाम लेखने तदा एवमेव लेखितुं ते आज्ञापयन्। यथा रूपद्वयम् एकत्रैव लिखित्वा तदनन्तरमेव एवम् अन्यस्य रूपस्य लेखनम् इति एवं नियमः। नो चेत् meaning remains the same, so interchangeably we can use both the forms. तदेव तदेव सम्यक्। अत्र नाम सिद्धान्तकौमुदीकारैः अपि एवमेव उक्तं। ब्रुवः लटः ब्रूधातोः लड्लकारस्य अर्थात् लटः परस्मैपदानाम् आदितः पञ्चानां नलादयः पञ्च वा स्युः विकल्पेन आह इत्येव वक्तव्यः इति नियमो न। अत्र वैकल्पिकत्वात् तस्य ब्रवीति इत्यपि वक्तुं शक्यते आह इत्यपि वक्तुं शक्यते। अतएव रूपद्वयं तत्र प्रदत्तं भवति। पञ्च वा स्युः ब्रुवश्च आहादेशः। ब्रुवः अन्ते विद्यमानस्य ब्रुवः इति षष्ट्यन्तग्रहणं तस्य ब्रुवः इत्युक्तौ तत्र ब्रू इत्यस्य च आहादेशः भवति।
आह इत्यादेशः नाम उच्चारणकाले तत्र तदेव उक्तम् आकारः उच्चारणार्थः आह इत्यत्र योऽयम् आह आहतुः आहुः आख्य आहतुः इत्यत्र योऽयम् आकारः भवति पञ्चेष्वपि प्रत्ययेषु सः आकारः उच्चारणार्थः प्रयुक्तः तत्र कोऽपि नियमो न यतोहि तत्र नाम सन्देहो भवेत् प्रक्रियावसरे तथा आ इत्यत्र आदेशः नाम कस्मात् सूत्रात् लब्धः इति अस्माकं मनसि एवं शङ्का समुदेति तदर्थं कौमुदीकारे उक्तम् आकारः उच्चारणार्थः यथा हकारादिषु अकारः उच्चारणार्थः इति आदावेव अनेन एवं भणितम् अत्रापि एवमेव आकारः उच्चारणार्थः आह आहतुः आहुः इति भवति प्रक्रियां यद्यपि वयं पश्यामश्चेत् तर्हि तत्र पृथक् तत्र आ इत्यस्य नाम अनेन सूत्रेणैव तत्र आ इत्यादेशः कृतः इति नियमो न प्रदत्तः न प्रदर्शितः तत्र प्रक्रियावसरे आकारः उच्चारणार्थः यदि एवम् उक्तं स्यात् चेत् तर्हि तथैव तत्र ग्राह्यं तत्र इतोपि तत्र प्रश्नः न सम्भवति अस्तु ब्रुवः पञ्चानाम् आदितः आहो ब्रुवः इति सूत्रेण लट् प्रयोगे आहे आह इति शब्दः इति लिखितम् परस्मैपदी लृट् प्रथमपुरुषे एकवचनम् परस्मैपदी धातूनां तद् लृट् भविष्यति लृट् इत्यत्र प्रथमपुरुषे एकवचनम् होली खेलनमागमिष्यति तथा भद्रा च भस्त्राम्बलात् माम् आलिङ्ग्य हरिष्यति प्रियतमम् माञ्चापि वर्षिष्यति तापं मे शमयिष्यति प्रणयतो युद्धं करिष्यत्यलम् संक्रोधं च वदिष्यति श्रितमपि स्नेहेन मां सुन्दरी होली खेलनं होली उत्सवः इत्युच्यते खलु तदेव स एव उत्सवः वर्ण्यते तत्र होली खेलनमागमिष्यति तथा भद्रा च वस्त्राम्बलात् कृष्णस्य उक्तिरियं भाति कृष्णः एवं कथयति यत् होली खेलनमागमिष्यति होली लीला भविष्यति आगमिष्यति भविष्यति इत्यर्थः तथा भद्रा सा काचन सखी भद्रा च भस्त्राम्बलात् भस्रा नाम पीचकारी इत्युच्यते खलु तत्र जलं तत्रैव एवं स्वीकृत्य तदाधारेण तत् सर्वत्र नाम सर्वेषामपि जनानाम् उपरि जलसेचनं यद्भवति तत्र साधनतमं यत् करणम् अस्माभिः उपयुज्यते तदेव भस्रा इत्युच्यते भस्त्राम्बलात् माम् आलिङ्ग्य हरिष्यति सा एवं करिष्यति माम् आलिङ्ग्य मां सम्परिषुज्य सा भद्रा मम हस्तात् वस्त्रां बलात्कृत्य सा नूनं हरिष्यति प्रियतमं माञ्चापि वर्षिष्यति किमर्थं वस्त्रायाः हरणं भद्रया कृतम् इति चेत् करिष्यति इत्युक्तम् इति चेत् मां प्रियतमं मां च वर्षिष्यति मम उपरि जलं सा सेचयिष्यति जलसेचनं सा करिष्यति मां जलेन सह नाम सिक्तं करिष्यति इति भावः प्रियतमं माञ्चापि वर्षिष्यति तर्हि तस्य करणस्य तदेव खलु अत्यन्तं परमं प्रयोजनं भवति वस्त्रायाः परमं प्रयोजनं किम् अन्येषाम् उपरि जलसेचनमेव तदेव जलवर्षणमेव तस्याः प्रयोजनं तापं मे शमयिष्यति अनेन किं भवति इत्युक्तौ किं भविष्यति इत्युक्तौ मे तापं मम हृदये योऽयं तापः अभूत् तमेव नाम तस्याः विरहेण इति वा तापं मे शमयिष्यति प्रणयतः तत्र जलसेचनेन मम तापं सा शमयिष्यति न्यूनीकरिष्यति मम तापं सा शमयिष्यति शमनं करिष्यति इति भावः प्रणयतो युद्धं करिष्यति अलं संक्रोधं च वदिष्यति श्रितमपि स्नेहेन मां सुन्दरी प्रणयतो युद्धं करिष्यति किमर्थं मां त्यक्त्वा अन्यत्र गतः अयि कृष्ण इतः परं नाहं त्वां द्रक्ष्ये इतः परं नाहं त्वां भाषये इत्यादि प्रणयतः नाम प्रेम
प्रेम प्रणयो नाम प्रेम खलु स्नेहः प्रेम इति भावः प्रणेदः तत्र क्रोधस्यापि प्रणयत्वं भवति इति भावः साक्षात् क्रोधः न कृतः सक्रोधं च वदिष्यति क्रोधेन युक्तं वचनं सक्रोधं क्रोधेन सहितं वचनं सा वदिष्यति अलं युद्धं करिष्यति इति भावः अलम् इत्यत्र पर्याप्तिः इत्यर्थो न अलम् इत्यत्र अत्यन्तम् इत्यर्थः कदाचित् पर्याप्तिः इत्यर्थो भवति परिसमाप्तिः पर्याप्तिः इत्यर्थो भवति अत्र प्रकरणे अलम् इत्यत्र अलं युद्धं करिष्यति अत्यन्तं सम्यक् इति भावः संक्रोधं च वदिष्यति क्रोधेन सहितं वचनं सा वदिष्यति किमर्थं मां त्यक्त्वा अन्यत्र गतः इत्यादि वचनं शितमपि स्नेहेण मां सुन्दरी शितमपि मां तां भद्रां यद्यप्यहं समाश्रयं तथापि समाश्रितं मामपि श्रितमपि श्रितो नाम समाश्रितः इति भावः समाश्रितं मां स्नेहेन सा सुन्दरी सौन्दर्येण परिपूर्णा सा श्रितमपि स्नेहेन मां सुन्दरी तथा एतत् सर्वं सा करिष्यति इति भावः सर्वत्र गमिष्यति हरिष्यति करिष्यति वदिष्यति शमयिष्यति इत्यत्र सर्वत्र लृट् लकारः प्रयुक्तः वयं जानीमः एवं परस्मैपदी लृट् उत्तमपुरुषे एकवचनं तत्र उत्तमपुरुषप्रयोगः द्रक्ष्यामि नूनं यमुनातटे तं वक्ष्यामि भावं मम हृद्गतं च क्रीडां करिष्यामि च तेन तत्र धन्या भविष्यामि विभूषिताहम् कृष्णविरहेण खिन्ना काचन सखी एवं सा वदति इति भावः नूनं यमुनातटे अहं नूनं यमुनातटे तं द्रक्ष्यामि तं यमुनातटे श्रीकृष्णं तं नूनम् अहं द्रक्ष्यामि मम हृद्गतं भावं च वक्ष्यामि अधुना मां त्यक्त्वा सः अन्यत्र गतः यदा अहं कालान्तरे तं यमुनातटे अहं द्रक्ष्यामि तदा मम हृद्गतं भावम् अहं नूनं वदिष्यामि वक्ष्यामि इति भावः वक्ष्यामि भावं मम हृद्गतं च वदिष्यामि इत्यर्थः क्रीडां करिष्यामि च तेन तत्र कोऽयं वा हृद्गतो भावः इत्याकाङ्क्षायाम् उच्यते क्रीडारूपः रासक्रीडारूपः तेन तत्र यमुनातटे एव अहं क्रीडां करिष्यामि अहं क्रीडिष्यामि इति भावः तया क्रीडया किं वा भवति अयि सखी किमर्थं क्रीडायां तव तादृशः आग्रहः प्रदर्श्यते इति चेत् धन्या भविष्यामि यद्यहं श्रीकृष्णेन सह यद्यहं क्रीडामि चेत् तर्हि अहं धन्या भविष्यामि क्रीडिष्यामि चेत् अहं धन्या भविष्यामि विभूषिताहं सर्वैरपि विभूषणैः विभूषिता अहं क्रीडां करिष्यामि तेन च अहं धन्या भविष्यामि तेन इत्यत्र उभयत्रापि एवम् अन्वयः कर्तुं शक्यते तेन श्रीकृष्णेन सह तत्र अहं क्रीडां करिष्यामि क्रीडिष्यामि तेन तेनैव कारणेन अहं धन्या भविष्यामि इति वा भावः आत्मनेपदी लन् मध्यमपुरुष एकवचनम् तदनन्तरम् आत्मनेपदं धातवः अत्र प्रदीयन्ते सानन्दं निशिराधयैव रमसे ये चन्द्रावलीं नेक्षसे ये ब्रूषे संसदि साम्यतां प्रतिदिनं त्वं प्रेयसीनां हरे ये भेदेनैव हि वर्तसे मम पुरपौणं दिधत्सेथ किं क्लेशं मे हृदये सदा वितनुषे ये मत्तस्मिते नैव ते ये
अयमेव कः श्लोकः नाम अधः किञ्चित् नीयताम् लैपटॉप मध्ये इतोपि किञ्चित् इतोपि हा तत्र कस्याश्चन गोपिकायाः वचनमिदं साक्षी राधये कृष्णा त्वम् अन्याः सर्वाः अपि गोपीः यदा अयं कतिपयाभिः क्रीडगत् तदा परेद्युः तं दृष्ट्वा तं हस्ते एवं सम्पीड्यमाना काचन सखी एवं कथयति हे कृष्ण त्वं सानन्दं निशि राधयैव रमसे हे कृष्ण त्वं सानन्दं निशि रात्रौ रासोत्सवे राधयैव रमसे त्वं राधया एव एव इत्यवधारणायाम् एव इति प्रयुक्तः अतः राधयैव सः रमसे अन्याः सख्यः भवता न दृश्यन्ते चंद्रावली नेक्ष्यसे चंद्रावली न पश्यसि त्वं चंद्रावली न पश्यसि चंद्रावल्यपि तव सखी एव खलु तव सखी एव खलु सापि चंद्रावली नेक्ष्यसे किमर्थं चंद्रावलीं परित्यज्य राधया सह अरमत् भवान् किमर्थं किमर्थम् एवं चंद्रावलीं परित्यज्य राधया सह व्यरमत् तत्र कृष्णेन एवं कथितमासीत् यत् नाम तथा भेदो नास्ति भेदो नास्ति प्रेमिकस्य तदा कीर्तनमपि अस्ति खलु भेदो नास्ति या या यथा यथा माम् इच्छति तथा तथा अहं तां प्रीणयामि तावदेव मम भेदो नास्ति यतोहि सर्वाः अपि सख्यः समानाः राधा वा अस्तु चन्द्रावली वा भवतु तुङ्गविद्या वा विद्यताम् सर्वासां सखीनां मध्ये भेदं नाहं पश्यामि इति एवं कृष्णः कथयति तथा ब्रूषे संसदि साम्यतां प्रतिदिनं त्वं प्रेयसीनां हरे हरे कृष्ण त्वं प्रेयसीनां प्रतिदिनं साम्यतां संसदि ब्रूषे सदसि यदा सर्वाः अपि सख्याः समागताः तदा सर्वासां सखीनां सभायां यदा अयं कृष्णः सर्वाभिरपि सखीभिः परिपृष्टः भवति तदा एवं कथयति अयं कृष्णः यत् न युष्मासु अहं भेदं न पश्यामि यतोहि युष्माकं साम्यताम् अहं आकलये समानः एव सर्वाः यूयं समानः एव सख्यः युष्माकं मध्ये भेदो नास्ति परन्तु वाचा भेदो नास्ति यद्यपि कथितं यद्यपि एवं कथितं तथापि चरित्रे भेदः सम्यक् तत्र आचरितः श्रीकृष्णेन भेदेनैव हि वर्तसे यतोहि यदि सर्वाः अपि सख्याः समानाः तर्हि सर्वासामपि सखीनां स्वीकरणं स्यात् खलु रासोत्सवे परन्तु सर्वाः अपि गोपिकाः अन्यत्र परित्यज्य एकामेव गोपीं यदि भवान् रमयति चेत् तर्हि तत्र भेद एव खलु प्रदर्श्यते भेदेनैव हि वर्तसे भेदेन एव हि त्वं वर्तसे भेदमेव खलु भेदमेव खलु भवान् नानटीति भेदेनैव हि वर्तसे मम पुरो
मौनं विधत्से अथ किम् मम पुरः मौनं विधत्से कथय कृष्ण किमपि कथय वदतु किमपि तव मुखे वचनमस्ति वा न वा मम पुरो मौनं विधत्से अथ किम् अनन्तरं किम् क्लेशं मे हृदये सदा वितनुषे मम हृदये सर्वदा क्लेशमेव करोषि दुःखमेव मम हृदयं करोषि त्वं दुःखमेव करोषि कथं दुःखम् अहं करोमि इति चेत् मन्दस्मितेनैव ते मन्दहासेनैव योऽयं मन्दहासः अधुना तव मुखे प्रकाशते तेन मन्दहासेन मम हृदये दुःखमेव भवति इति नाम अत्यन्तं माधुर्यरसयुक्तम् इदं पद्यं भवति अस्तु सर्वत्र रमसे नेक्षसे नाम यद्यपि अत्र व्याकरणे एव अस्माकम् आग्रहः भवति तथापि सः आग्रहः अधुना भज्यते श्लोकस्य माधुर्येण सः आग्रहः भज्यते पाठसमये अपि तथैव यदा गुरवः अपाठयन् नः तत्काले आचार्यः व्याकरणांशं परित्यज्य श्लोकस्य माधुर्यं कियदस्ति अनिर्वचनीयमस्ति एव खलु इत्येव ते अपाठयन् अतः मम मनोऽपि तत्रैव प्रवर्तते अस्तु यतोहि अत्र नाम ईक्षसे रमसे इत्यत्र वयं सर्वम् इदं जानीमः आत्रेपदी लट् उत्तमपुरुष एकवचनं तत्र उत्तमपुरुषप्रयोगः यतोहि नाम अत्र किमर्थं नाम मध्यमपुरुषप्रयोगः उत्तमपुरुषप्रयोगः वा किमर्थम् अत्र प्रदीयन्ते इत्युक्तौ अस्माकं नाम प्रभाषणकाले सौकर्यार्थं झटिति अस्माकं मुखे यदि एते धातवः एवं एते प्रयोगः यदि अस्माकं इतः प्राक् एव एतस्य ग्रन्थस्य पठनेनैव यदि अभ्यस्ताः स्युश्चेत् तर्हि अस्माकं प्रभाषणकाले झटिति ते मुखे आयान्ति तावदेव तदर्थम् अनुकूलार्थम् कामये तव पादाब्जं कामिदार्थ फलदायकं हरे कामये तव पादाब्ज सेवनं क्षम्यता तप्पा पिडिचिट्टे कामये तव पदाब्ज सेवनं कामितार्थ फलदायकं हरे प्रार्थये मम हि जन्म जन्मनि त्वामहं मनसि सन्ततं भजे कीर्तनवते रचितम् कामये तव पदाब्ज सेवनं हे कृष्ण तव पदाब्ज सेवनमेव अहम् इच्छामि कामये इच्छामि कामितार्थ फलदायकं हरे पदाब्ज सेवनं किमर्थम् इच्छसि इति चेत् कामितार्थ फलदायकं भवति खलु तव पदाब्ज सेवनं कृष्णस्य पादाब्ज सेवनं कृष्णस्य पदमेव अब्जं पदाब्जं तस्य सेवनं कैङ्कर्यम् इत्यर्थः कृष्णस्य चरणयोः यत् कैङ्कर्यम् अस्माभिः क्रियते तेन अस्माकं यद्यत् कामितार्थाः भवन्ति ते सर्वेपि कामितार्थाः कृष्णस्य पादाब्ज सेवनमेव ददाति इति भावः कामितार्थ फलदायकं हरे तर्हि को वा अयं कामितार्थः कामितः अर्थः तव कः भवितुमर्हति इति चेत् तदुच्यते प्रार्थये मम हि जन्म जन्मनि त्वामहं मनसि सन्ततं भजे नाम कृष्णस्य पादाब्ज सेवनं कृष्णव्यतिरिक्त वस्तुलाभाय न इदम् अवधेयम् सर्वैरपि साधुभिः तत्र कैङ्कर्यनित्यनिरतैः भवदेकभोगैः नित्यैः अनुक्षणनवीनरसार्त्रभावैः इति भट्टैरपि एवम् उक्तम् पराशरभट्टैरपि एवम् उक्तम् कैङ्कर्यनित्यनिरतैः कैङ्कर्ये एव नित्यं निरताः भवन्ति केचन वैष्णवाः किमर्थं कैङ्कर्यं कुर्वन्ति इति चेत् भवदेकभोगैः तैः कश्चन भोगः अनुभूयते तत्र भोगविषयः कश्चन अनुभूयते को वा अयं भोगविषयः इत्युक्तौ भवान् एव रङ्गनाथ एव तत्र यथा लोके सामान्यजनाः कमपि क्षुद्रं पानीयं किञ्चन पीत्वा यथा तत्र तद् भोगहीनमपि तत्र स्वबुद्ध्या तत्र भोगं प्रकल्प्य ते तु तत्पाने एव निमग्नाः भवन्ति मुग्धाः एवं कथं भवन्ति
तद्वदेव एते अपि मुग्धाः भवन्ति परन्तु अनयोर्मध्ये वैलक्षण्यं किमित्युक्तौ तत्र उपरतिः दरी दृश्यते लोकेषु भगवतः रङ्गनाथस्य भोगे उपरतिः न क्वापि दृश्यते अत एव भवदेकभोगैः भवान् एक एव भोगः येषां तैः भवदेकभोगैः इति तत्र एवं तदेव अत्रापि प्रार्थये मम हि जन्म जन्मनि त्वामहं मनसि सन्ततं भजे मम जन्मनि जन्मनि प्रार्थये प्रार्थये मम हि जन्म जन्मनि मम जन्म जन्मनि इति तत्र अन्वयः अहम् इदमेव प्रार्थये मम जन्म जन्मनि त्वामहं मनसि सन्ततं भजे इति यत् तदेव प्रार्थये मम मनसि भवानेव भूयात् इत्यहं प्रार्थये आत्मनेपदी लोट् प्रथमपुरुषे एकवचनम् ध्रियतां श्रीगुरोराज्ञा क्रियतां तस्य सेवनं वर्धतां माधवे भक्तिः बोधतां भुवनत्रयो श्रीगुरोः आज्ञा ध्रियता भावकर्मणोः लोट् आत्मनेपदी ध्रियतां श्रीगुरोः आज्ञा गुरोः आज्ञा गुरुः यद्यत् उपदिशति सोऽयम् उपदेशः तथैव ग्राह्यः क्रियतां तस्य सेवनम् एवं तस्य आज्ञां सम्प्राप्य किं कर्तव्यम् इत्युक्तौ तस्यैव श्रीगुरोः सेवनं क्रियताम् गुरोः सेवनं कुर्वन्तु इति भावः वर्धतां माधवे भक्तिः तेन सेवनेन किं लभ्यते इत्युक्तौ माधवे भक्तिः वर्धतां माधवे भक्तिर्भवति अतः गुरोः सेवनेन कृष्णे विद्यमाना या भक्तिः सा भक्तिः प्रतिदिनं सा वर्धते इति भावः वर्धतां माधवे भक्तिः सर्वत्र नाम विधि लोट् लकारः प्रयुक्तः विधिः अत्र विधीयते वर्धतां माधवे भक्तिः मोदतां भुवनत्रयम् यदि भक्तिः वृद्धा स्यात् चेत् वर्धिता स्यात् चेत् तर्हि भुवनत्रयं सन्तोषास्पदं स्यात् अतः मोदतां भुवनत्रयं मोदतां सन्तोषं प्राप्नोतु इति भावः आत्मनेपदी लोट् मध्यमपुरुष एकवचनम् कुरुष्व गुरुकैङ्कर्यं भजस्व भगवत्पदं वृणीष्व च सतां सङ्गं शृणुष्व चरितं हरेः कुरुष्व गुरुकैङ्कर्यं गुरोः कैङ्कर्यं कुरुष्व कुरु इति अर्थः भगवत्पदौ भजस्व भगवच्चरणारविन्दं भजस्व भजस्व भगवत्पदं वृणीष्व सतां सङ्गं शृणुष्व चरितं वरेः अत्र शृणुष्व इति भवति वा यतोहि अयं धातुः अयं परस्मैपदी धातुः खलु शृणु इत्यर्थो ग्राह्यः शृणुष्व चरितं हरेः इति भवति विचारणीयः हरेश्चरितं शृणु इत्यर्थो ग्राह्यः परन्तु अत्र नाम शृणुष्व इति न भवति यतोहि शूश्रवणे इति योऽयं धातुरस्ति सः परस्मैपदी धातुः आत्मनेपदी न आत्मनेपदी लोन् मध्यमपुरुषे एकवचनम् सतां समाजं सततं भजध्वं श्रीकृष्णलीलां सरसं शृणुध्वम् गुरोश्च सेवां विनताः कुरुध्वम्
तत्पादभक्तिं च फलं वृणीध्वम् सतां समाजं सततं भजध्वम् साधुसङ्गं सदा भजन्तु इति भावः श्रीकृष्णलीलां सततं शृण्वन्तु इति भावः गुरोः सेवां विनताः सन्तः गुरोः सेवां कुर्वन्तु तत्पादभक्तिं च फलं वृणीध्वम् तत्पदेन आचार्यो ग्राह्यः आचार्याणां चरणारविन्दयोः भक्तिरेव फलं तदेव अत्यन्तं फलं तदेव वृणीध्वम् इति भावः आत्मनेपदी लिट् प्रथमपुरुष एकवचनम् वयं परिसमापयामः अत्र ववृधे रामचन्द्रोऽयं इक्ष्वाकुकुलवारिदो मुमुदे कोसलेन्द्रोऽपि चकोरयव सादरम् भेदे युधिष्ठिरो राज्यं द्वारकेश साधतः बुबुधे विविधान् भोगान् विदधे पालनं दृढ ववृधे मुमुदे भेजे बुभुजे सर्वेपि आत्मनेपदी लिट् प्रथमपुरुषे एकवचन प्रयोगविशेषाः रूपकालङ्कारः इक्ष्वाकुकुलवारिधम् इक्ष्वाकुकुलाख्य सागरे रामचन्द्रः अयं ववृधे रामचन्द्रोदयः तत्र सम्पन्नः कोसलेन्द्रोऽपि चकोर इव सादरं मुमुदे दशरथोऽपि चकोरपक्षी इव चकोरपक्षी यथा चन्द्रं दृष्ट्वा अत्यन्तं मोदं प्राप्य तथा अयमपि मोदं प्राप्तवान् तथा युधिष्ठिरः द्वारकेशप्रसादतः राज्यं भेजे द्वारकायाः ईशः श्रीकृष्णः तस्य प्रसादतः तस्य अनुग्रहेण राज्यम् इन्द्रप्रस्थं राज्यं भेजे प्राप्तवान् विविधान् भोगान् बुभुजे विविधान् भोगान् नानाविधान् भोगान् सः प्राप्तवान् पालनं नृणां विदधे आत्मनेपदी लट् प्रथमपुरुषे एकवचनम् अकुरुत निदधर्मं श्रद्धया पुण्डलीकः अपि अमनुत पितरौ स्वौ भक्तिपूर्वं स्वदेवम् तदिह सपदि साक्षात् आगतं वासुदेवं ह्यभजत महोदय कृपया विनिवेश महोदय 40th page not available in PDF 41 only we have इदानीं ववृधं मुमुदे बेजे बुभुजे तदेव अस्ति तदनन्तरम् आत्मनेपदी परस्मैपदी प्रयोगविशेषाः एव अस्माकं PDF मध्ये अस्ति पेज् 42 40 इस् मिस्सिङ्ग् तद् भवान् कृपया प्रेषयति किम् अहं प्रेषयिष्यामि कृपया धन्यवादाः इदानीं पुनः एकवारं अहम् अधुना श्लोकं पठामि पठित्वा अहं पाठं परिसमाप्य अग्रिमकक्षायां भवान् प्रेषयति चेत् वयं प्रिण्ट् औट् कृत्वा नोट् कुर्मः तदेव तर्हि अत्रैव स्थापयामि अत्रैव उपसंहरामः एवम् अत्र परिसंस्था अहं प्रेषयामि धन्यवादाः महोदय अहं प्रेषयामि पुटं प्रेषयामि राधे कृष्ण हरे रामे कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे श्रीगुरुभ्यो नमः राधे कृष्ण